आंजनेय गायत्री ध्यानं त्रिकालवंदनं श्री आंजनेय स्वामी परदेवताभ्यो नमः। ध्यानम् उद्यदादित्यसङ्काशम् उदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोर्भ्यां कलये मारुतात्मजम् अञ्जनानन्दनं वीरं जानकीशोकनाशनं कपीशम् अक्षहन्तारं वन्दे लङ्काभयङ्करम् आञ्जनेयम् अतिपाटलाननं कञ्चनाद्रिकमनीयविग्रहं पारिजाततरुमूलवासिनं भावयामि पवमाननन्दनम् उल्लङ्घ्य सिन्धोः सलिलं यशोक्यवाह्निं जनकात्मजाय आदाय तेनैव ददाह लङ्कां नमामि तं प्राञ्जलिराञ्जनेयम् अतुलितबलधामं स्वर्णशैलाभदेहं धनुजवनकृशानं ज्ञानिनाम् अग्रगण्यं सकलगुणनिधानं वानराणाम् अधीशं रघुपतिप्रियभक्तं वातजातं नमामि गोष्पदीकृतवारशिं वशकीकृतराक्षसां रामायणमहामाला रत्नं वन्दे अनिलात्मजम् यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं बाष्पवारी परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम् अभिषीकृतमार्तन्दं गोष्पदीकृतसागरं तृणीकृतदशग्रीवम् आञ्जनेयं नमाम्यहम् मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूतमुख्यं श्रीरामदूतं शिरसा नमामि आञ्जनेय गायत्री ॐ आञ्जनेयाय विद्महे वायुपुत्राय धीमहि तन्नो हनुमत् प्रचोदयात्। आञ्जनेय त्रिकालवन्दनं प्रातस्मरामि हनुमन् अनन्तवीर्यं श्रीरामचन्द्रचरणाम्बुजचञ्चरीकं लङ्कापुरीदहननन्दितदेववृन्दं सर्वार्थसिद्धिसदनं प्रथितप्रभावं माध्यमं नमामि वृजिनार्णवतारणैकाधारं शरण्यमुदितानुपमप्रभावं सीतादिसिन्धुपरिपोषणकर्मदक्षं वन्दारुकल्पतरुम् अव्ययम् आञ्जनेयम् सायं भजामि शरणोपस्मृताखिलार्ति पुञ्जप्रणाशनविधौ प्रथितप्रतापम् अक्षान्तकं सकलराक्षसवंशधूमकेतुं प्रमोदितविदेहसुतं दयालुम्